मजमे सत्यम मजमे स्वाहा अनवक्तारं अनश्रोतारं अनभगारं अनअरूपारं अनहुष्यं अनविस्तार अनपुरस्तार अनोत्तरात्तार अनक्षणेत्तार अनचोर्भात्तार अनाभिलात्तार सर्वलोकानां बालदाय सिन्दात् स्वाहा त्वं वाङ्मयस्तज्ञमयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानोऽसि स्वाहा सर्वं जगतं वक्तो गायते सर्वं जगतं वक्तस्तिष्ठते सर्वं जगतं वेश्रये सर्वं जगतं वै प्रत्येते त्वं भूमिरापो नमः त्वं चत्वारमात्मकानि स्वाहा त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां यौवनोत्थान्य नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्त्रों स्वाहा गणानं पूर्णमुच्चार्य वर्णानं निरन्तरात् अनुस्वारः परतरः अर्धेन्द्रसुतां तारेण विध्वम् एतत्निमस्वरूपम् अकारः पूर्वरूपम् अकारोद्धरूपम् अनुस्वारश्चान्दरूपम् पञ्चमोत्तररूपम् नानसन्धानं संहृदा सन्धिः सैषा गणेशविद्या गणपतिषिः विद्युत्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः स्वाहा ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा दण्डं चतुर्हस्तं भाषणं शधारणं प्रदं च वरदं हस्ते भ्राणं शगद्वनं दत्तल्लं मूलं षोडपकर्णकं वित्तवासितं दत्तगन्धां वित्ताङ्गं रक्तपुष्पं सुपूर्णं भक्तार्गम्बरं देवं चमत्कां मूर्च्छनम् आविर्भूतं वीरितालोकपदे प्रभातम् एवं ध्यायितो नित्यं सोऽगीगणाङ्गरे स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः स्वाहा मूर्ति गणपति एतत् सर्वशीर्षज्योतिते ब्रह्मभूयाय